अंतत्वत्पक्षपाते सैनिककलहे धृत्यमध्यस्थवत्वाम् सुराश्चिद्धा तीर्थानि नमः तत्सेवार्तो सिदास्तर्वे दाने लीलाङ्गदार्थया सर्वमङ्गलसंयुक्ता वेदवाक्यादिबोधनेः सहस्रधारयास्नानं कर्तुं देवप्रदेश शंखधार रक्षधार सहस्रधार बलवाद्यं गट्टुमेळं ओम शरणमित्रस्यं वरुणः शरण भवद्वर्धवा शरण इन्द्रो बृहस्पतिः शरण विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वानो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अहं वदिष्यामि सत्यं वदिष्यामि तन्मनमवद तद्वक्तारमवद अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ब्रह्मविदा दक्षिण पक्षः सत्यमुत्तर पक्षः योग आत्मा पृथिवी मुच्छं प्रतिष्ठा तदप्येन श्लोको भवति भेषास्माद्वातः पवते भेषादेति सूर्यः भेषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मे मागुषा भवते युगास्यात् साधयुगा ध्यानिकाः
वसिष्ठा दृढिष्ठा बलिष्ठा तस्यैन पृथिवी सर्वा वित्तस्य पूर्णा स्यात् यद्